तन्नो दीप प्रचोदयात् यावत् पूजावसानकं तावत् सुस्थिरो जयमङ्गलम् ताम्बूलपत्रं शुभरक्षकङ्कणं निशाचरो अस्मै ब्रह्म च ब्रह्मा च आयुर्कीर्तिं प्रजानतो दीपाराधना ओम केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा ओम गोविंदाय नमः विष्णवे नमः वरसुप्तनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः वासुदेवाय नमः प्रद्युम्नाय नमः पुरुषोत्तमाय नमः अरोक्षजाय नमः नारसिंहाय नमः ओं जनः ओं तपः ओं सत्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् प्रसन्नवदनञ्जाय सर्वशान्तये अभीष्टार्थसिद्ध्यर्थं पूरितो यस्सुरासुरै सर्वविघ्नहरैकसादिके शरण्ये गौरी नारायण नमोऽस्तुते आभरामहतां सर्वसम्पदा लोकाभिरामं श्रीरामं चन्द्रवलङ्कदेव विद्यावनन्दैवलन्देव लक्ष्मीवदेशी देवसुरामे लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीवेन्द्रगर्भाभ्यां नमः मातुदेवोर्वा माता पितृसमन्दैवं न दैवं विमर्चयेत् सर्वतीर्थफलज्ञेयं मातृवन्दनं सदा माता पितृसमन्दैवं न दैवं विमर्चयेत् स्वामिदेवेन सर्वतीर्थफलज्ञेयं मातृवन्दनं सदा गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरा गुरु साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः राकेश नामधेयस्य पुण्येश्वर इंటి పేరు కొండూరు వంశోద్భవస్య లక్ష్మణ నామధేయస్య సువర్ణ నామ్ని రాజేష్ నామధేయస్య సాగరికా నామ్ని సహస్ర నామ్ని మణికంఠ నామధేయస్య సకుటుంబస్య సపరివారస్య సపాండవస్య చెప్పండి అస్మాకం మమ సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మ అర్థ కామ మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం మమ మండల దీక్ష అంతర్గత హరిహరపుత్ర అయ్యప్ప స్వామి సంపూర్ణ అనుగ్రహ ప్రసాద సిద్ధ్యర్థం అన్యోన్య బ్రాహ్మణ గురు సహాయ द्वारा मणिकंठ स्वामी अष्टोत्तर शतनाम परिपूजनम अहम करिष्ये अक्षंतल कुरुक्षेत्रस्तु अक्षंतल लीडु संकल्प्य संकल्प सिद्धिरस्तु तदंग कलिशानंत करिष्ये आयामि सामयामि कुर्यामि शुद्ध जलाय महे पाशस्ताय महि तन्नो वरुणः प्रचोदयात् तत्त्वायामि ब्रह्मणामन्दमानस्तदाशास्ते मानोर्वे अहेन मानोवृणे समानाय प्रमोषे कलशस्तोवर्णाय नमः गंगा गोदावरी कृष्णवेणी तुंगभद्रा मलापाली कावेरी उतमाला ताम्रवर्णी विशोका गंडकी विचित्रिका पंबा सकल नदी जलाननावाहयामि स्थापयामि पूजयामि गंगे शिवा गोदावरी नर्मदे सिंधु कावेरी जलेस्मिन् सन्निधिं कुरु आकंशे सुधामृत पवित्रे परिशिष्यते उक्तै यज्ञे शोभर्थति कलशंलो आकुलतोटी ओम अंट 5 सार्लु कలుపు నీళ్ళను ओंकार मंत्र संयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओंकाराय नमो नमः ओंकारेण संप्रोक्ष्य अपवित्रपवित्रो वा सर्वावस्थांगतो वा यस्मरेत् पुण्डरीकाक्षं सभाभ्यां कलशे पुण्डरीकाक्षाय नमः सभादेनामस्तेरो मात्रास्माद्रङ्गमाभो श्रेष्ठामरापो जनिता जनः पंचामृतं निक्षिप्य प्रदक्षिणा आप्यायश सवेन्द्रेक्षत्सो मृष्ट्यो बबावादिस्य संगठे दधिग्राम्नोगादशविष्णोदस्रसभाजनः सर्विनोगागणप्रायोगुंशितादिशतो मर्केण सर्वयामि शुद्धोदकस्नानान्तरेण गणेशाम्बिकाय नमः वस्त्रोपवस्त्रार्थे कार्पासवस्त्रं समर्पयामि वस्त्रस्योपरि गन्धद्वारा गन्धं
गन्धद्वारान्तुरादर्शाङ्करेषणे ईश्वरीं सर्वभूतानां त्वामिवोपवेश्यं गन्धं परिकल्पयामि हरिद्रकाचूर्णं समर्पयामि कुङ्कुमविलेपनं समर्पयामि परिमलद्रव्याणि समर्पयामि कुङ्कुमविलेपनं समर्पयामि परिमलद्रव्याणि समर्पयामि पूजार्थे ऋतुकालोद्भव सौभाग्यद्रव्याणि परिकल्पयामि गणेशाम्बिकाय नमः मलाय नमः ओं विघ्नराजाय नमः ओं धूमकेतवे नमः ओं गणाध्यक्षाय नमः ओं बालचन्द्राय नमः ओं वक्रतुण्डाय नमः ओं सूर्यकर्णाय नमः ओं हेरम्भाय नमः ओं स्कन्दे नमः पुष्टे नमः तुष्टे नमः आत्मकुलदेवताय नमः ब्राह्मणे नमः माहेश्वर्ये नमः कौमार्ये नमः वैष्णव्ये नमः वाराश्ये नमः चामुण्डाय नमः महाकाल्ये नमः महालक्ष्मे नमः महासरस्वत्यै नमः बालाप्रभुसुन्दर्यै नमः ललितापरमेश्वर्यै ब्रह्मणि मार्गां कृत्वाय नैवेद्यनिवेदयामि मध्ये मध्ये उदकानि द्रव्यामि पूर्वाभोजनं द्रव्यामि उत्तराभोजनं द्रव्यामि हस्तं प्रक्षालयामि मुखं प्रक्षालयामि पादौ प्रक्षालयामि रोगपत्रार्थे चन्द्रं द्रव्यामि मङ्गलमहनीराजनदीपं कर्पूर भस्ममे सुन्दराय नमः सुन्दरमूर्तये नमः विष्णुहस्ताय नमः सर्वाभीष्टप्रदायिने नमः शक्तियुक्तप्रार्शिताय नमः महाश्रेष्ठाय नमः महातेजाय नमः दिव्यालंकार संयुक्ताय नमः अनंगमदनाय नमः अनंगमदनातुराय नमः शंकरास्वामिदेवतास्य गंधारास्वामिदेवताभ्यो नमः नानाविध परिमल पत्र पुष्पाणि परिकल्पयामि पुष्पस्योपरि धूपमाघ्रानिवेद्यं कुमरं कर्मुद्रगुड यात्रे नमः चतुर्थात्रे नमः पंचभूतात्मने नमः नीलाय सत्यं वर्तेन परिहंचामि तव सोमोपस्रं स्वाहा ओम प्राणाय स्वाहा ओम पानाय स्वाहा ओम ज्ञानाय स्वाहा रोद्राते चंदनं समर्पयामि मंगलमहनीराजनदीपं संदर्शयामि ओम हिरण्यपात्रं मधुरपूर्णं ददाति मधुभ्यो सानिते एकदा ब्रह्मणोपहते देवयमानाष्टे रोद्राति आनन्दरीयाय परिकल्पयामि नीराजनान्ते शुद्धारुणीं कुर्यामि नेत्रे सुरक्षादारयामि नमस्करोमि पाञ्चजन्याय विद्महे पावमानाय धीमहि तन्नः शङ्खः प्रचोदयात् शङ्कराचार्यदास्य गन्धाराचार्यदाभ्यो नमः अक्षरेण पुरुषस्तमो ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्वरान् शृण्वन्नो दिवसेदसादनं सिद्धिबुद्धिसमेत श्रीमन्महागणाधिपतये नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि रत्नकसिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं शान्तिः ओम लं नमस्ते गणपतये तमेव प्रत्यक्षं दत्तमसि तमेव केवलं कर्तासि तमेव केवलं दत्तासि तमेव केवलं हर्तासि तमेव सर्वं कल्पितं ब्रह्मासि तं साक्षादात्मासि नित्यं रुचं वच्मि सत्यं वच्मि अवत्तमा अवभक्तानो अवश्रोतानो अवचोद्वातात् अवातरातात् सर्वतो मां पाहि पाहि समर्तात् तं वाङ्मयस्त्वं चिन्मयः तं आनन्दमयस्त्वं ब्रह्ममयः तं सच्चिदानन्दाति योऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगेन तत्त्वो जायते सर्वं जगेन तत्सत्तिष्ठति सर्वं जगेन त्वयि देवेशति सर्वं जगेन त्वयि पच्यते तं भूमिरापो नलो निलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयाधीरः तमोस्तात्रयाधीरः तं देहत्रयाधीरः तं कालत्रयाधीरः तं मूलाधारासोच नित्यं तं शक्तित्रयात्मकः त्वां योगिनो ज्ञायते नित्यं तं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं रक्तवासं रक्तगन्धामृताङ्गं रक्तपुष्पैशुभूषणं भक्त्यानपिनदेवं जगत्कारणमर्चितम् आविर्भूतं दृश्यारो प्रक्षेत् पुरुषात्मनम् एवं जायसयो नित्यं स योगी योगिनां वरः नमो प्रातपदये పోయాలి ఇంతనే పోయాలి విగ్రహాలకు పట్టుకుంటుంది ఇట్లా కలుగుతా పోతుంది नमो व्रातपदये नमो गणपतये नमः प्रमदपदये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने वक्रतुण्डाय प्रचोदयात् नमो व्रातपदये नमो गणपतये नमः प्रमदपदये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुराय श्रीवरदमूर्तये नमः महागणाधिपतये नमः पंचामृतं पयोनितं पयोनितं शर्करावं संयुक्तं स्नानार्थं प्रविशदा आप्यायस्य समेते विशदस्यो ऋषियो भवापादिस्य संगते तदिग्रामोकाशविष्णोस्सवाजना सुरविनोमुकागणशितान्यतो पंचामृतेन स्नपयामि पंचामृतस्नानान्तरेण नारीकेणपरोदकेन स्नपयामि यस्मात् तस्मात् शिरोमेस्य तस्याग्रं प्रयच्छ मे परोदकेन स्नपयामि
अतः शान्तिं प्रयश्च मे नारीकेलफलोरकेन स्नापयामि नारीकेलस्नानान्तरेण पुनरशुद्धोरकेन स्नापयामि चुकनीळु वै शुयामि गन्धं परिकल्पयामि चालु गन्धं बिट्टु गुणहत्तार श्रीब्रह्मः वरसिद्धिविनायक स्वामी देवता सुप्रियता सुप्रसन्ना वरदा चण्डीश्वराय नमः उत्तरचण्डीश्वराय नमः गणपति निर्माल्यं विसृजेत् विलेपनं परिकल्पयामि वस्त्रा सुवसना पूजमानादये नमः ओम गणेशाय नमः पूजयामि ओम येकदन्ताय नमः पूजयामि ओम शूर्पकर्णाय नमः दाने पूजयामि ओम विग्रहाय नमः दिग्गे पूजयामि ओम भगवानाय नमः ओम पूजयामि ओम मेरम्बाय नमः गणेश पूजयामि ओम लंबोदराय नमः ओम पूजयामि ओम गणनाथाय नमः ओम पूजयामि ओम गणेशाय नमः ओम पूजयामि ओम शूर्पकर्णाय नमः गणपं पूजयामि ओम पार्वताय नमः स्थान पूजयामि ओम देवताय नमः गणपं पूजयामि ओम संदागिराय नमः संदो पूजयामि ओम विकम्पे नमः ओम संदागिराय नमः ओम अव्ययाय नमः ओम भूताय नमः ओम दक्षाय नमः ओम अध्यक्षाय नमः ओम द्विप्रियाय नमः ओम अग्निर्माते नमः ओम इंद्रसेवराय नमः ओम वाणीपदाय नमः ओम अव्ययाय नमः ओम सर्वसिद्धिप्रदायकाय नमः ओम सर्वधनयाय नमः ओम शिवाय नमः ओम शुद्धाय नमः ओम बुद्धिप्रियाय नमः ओम शान्ताय नमः ओम ब्रह्मचारिणे नमः वेदानाय नमः दैमात्रे नमः ओम अनुसूत्याय नमः ओम भक्तिविक्रमराजकाय नमः ओम येकदन्ताय नमः ओम चतुर्बाहुवे नमः ओम चतुराय नमः ओम शक्तिपदाय नमः ओम लंबोदराय नमः ओम शूर्पकर्णाय नमः ओम हरये नमः शासनाय नमः रुद्रे नमः देवप्रियाय नमः ईश्वराय नमः गणे नमः चक्रे नमः शास्त्रे नमः श्रीराय नमः अजाय नमः प्रगाराय नमः श्रीवरे नमः सुरेश्वराय नमः राजवेदे नमः यज्ञाय नमः हरिकर्मशासनाय नमः चन्द्रचूडामणे नमः शीघ्राय नमः सौम्याय नमः प्रतिमानदायकाय नमः कान्ताय नमः दैवदत्ताय नमः स्नानविग्रहाय नमः ज्ञाने नमः दयाकाय नमः कान्ताय नमः मन्दिरविद्याय नमः भूमिपराक्रमाय नमः श्रीकण्ठाय नमः अमेयाय नमः ब्राह्मणदासाय नमः निर्मलविग्रहाय नमः समस्तविग्रहाय नमः आयने नमः मुषवाय नमः वृषाय नमः वृषाय नमः प्रसन्नात्मने नमः सर्वसिद्धिप्रदायकाय नमः सिद्धिबुद्धिसमेत श्रीमन्मः गणाधिपः प्रशान्तंగా చేయమ్మా పూజ మంచిగా पुष्पाणि परिकल्पयामि अल्लेकादशगन्धेने मालिचारिणे प्रभो अयाकानि पूजाकं पुष्पाणि प्रतीक्षा साध्यां प्रवत्संस्थितदीपं दर्शयामि अंशरः नैवेद्यं ताम्बूलं कोबलं एकदा ब्रह्मणोपहर्ते गदेव यजमानास्ते जोर्दाते कमलादं च विराजं च श्रीर्यासने गृहे लक्ष्मीराजस्यां गेदयामा परिपादया आनन्दनीराजनं परिकल्पयामि नीराजनानन्तरेण शुद्धाचमनीं स्वरूपयामि नेत्रे सुरक्षां धारयामि नमस्कारान् समर्पयामि नमस्करोमि एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् अस्मदाचार्य पर्यन्तां वन्दे गुरुपरम्पराः वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं सत्पुरुषाय विद्महे महासेनाय समर्पयामि मुखे आचमनीयं समर्पयामि मुखे आचमनीयं योगवासा गोचेराधना अहिराक्षके योगशुद्धमोर्धा तस्य बाधेदेनः पुस्तेरो मात्रा तस्मात् रङ्गमाम्बो यस्य क्षयाय वदा पूजने साधनः शुद्धोरकेन स्नपयामि शुद्धोरकस्नानान्तरेण ओं तत्संयोगावणे सहस्रशीर्षः पुरुषः सहस्रवान् सर्वं विश्वदोर्ध्वः सत्यदिष्टदशाङ्गुलं पुरुषे वेदं सर्वं यत्पुरुषं कावाలని ఆయన పూజకు రాలేదు ఏదన్నేనాభివహతే ఏతావాదస్య మహిమా నీళ్ళు అహోజాయాసుషభూష ఆదోర్సవిశ్వాభూతాని విపాదస్యావృందిరే విపాదోదే పురుషः విపాదోస్యేహ పరమాత్మనా విశ్వవ్యగ్రామో చాశాధయవి తస్మాత్ విరాజాయత విరాహో పురుషः ప్రజాతో శిర్ష దశాత్మో గ్రహ
पुरुषेण पंचामृतम् यत्पुरुषेण देवस्मादाय गोव्यादा गावो तस्मादाय यत्पुरुषं लिलाविकल्पेन मुखगिरस्य गौवा गुरुपादावचेते ब्राह्मणवसंगमासे बाहुराजनग्रह गुरुतरसेते मास्तान धर्मानि पदमाम्यासनो एहनाकं महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यस्सम्भूतं पृथिवीरसाश्च विश्वकर्मणः समवर्तताभिः तस्सत्त्वष्टाविदद्रोपमेते पुरुषस्य विश्वमा जानमग्रे वेदाहमेतं पुरुषं महन्तं मारिच्यवर्णं तपसस्तु पारे सर्वाणि रूपाणि विचलीरः नामानि रूपाणि पुरञ्जरासे दाता पुरसात् यो देवेभ्यो आर्पदेयो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमोर्जाय ब्राह्मणे विषं ब्राह्म्यं जनेन्द्र देवाग्रे तद्ब्रह्मण्यस्य युं ब्राह्मणं विद्यात् तस्य देवा सर्वसे स्वेच्छते लक्ष्मीर्वत्नां मनुषाणां सर्वमनुषाणां तत्संयो गन्धं तत्संयो रामृणीमहे गातुं यज्ञाय गातुं यज्ञपदे देवी सहस्रमानुषेभ्यः ऊर्ध्वन्दिगाद्वेषं शरणोऽस्तदिपदे शञ्जलश्वरे ओं शान्ति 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 अनया पंचामृतपूजनेन भगवान् सर्वात्मका सर्वं श्री आवाहिता वल्ली देवसेन समेत सुब्रह्मण्येश्वर स्वामी देवता अक्षतैः पूजयामि ओं बालदेवी रूपाय नमः पूजयामि दासदेवाय नमः जाने पूजयामि रुद्राय नमः के पूजयामि वैराजाय नमः ओं पूजयामि बालगणपतये नमः पूजयामि भगवानाय नमः पूजयामि सर्वा विष्णुनाय नमः पूजयामि ओं विशालक्षसे नमः अक्षतं पूजयामि ओं योगराय नमः ओं पूजयामि योगेन्द्राय नमः गणपतये पूजयामि भगवानाय नमः पूजयामि सदाय नमः नासां पूजयामि नमोते नमः दोतं पूजयामि रुद्राय नमः पूजयामि गोविन्दगाय नमः पूजयामि विजय नमः पूजयामि त्रिलोकगुरवे नमः शरपूजयामि भस्मोत् गोविन्दविग्रहाय प्रभवे नमः विकटाय नमः विघाताय नमः विवाहनाय नमः जयभुजाय नमः विजन्नेत्राय नमः विक्तराय नमः विशालप्रभुजाय नमः आदिगाधमाय नमः लक्ष्मणवृन्दाय नमः सुताय नमः प्रवृत्ताय नमः उन्नताय नमः सुरसिन्धुराध्यक्षाय नमः देवसेनापते नमः प्राज्ञाय नमः कुमारवे नमः रक्तवत्सलाय नमः उमासुताय नमः वटवे नमः वटवेन्द्रे नमः कृष्णे नमः नमस्ते नमः गानाय नमः नवरामेशे नमः ब्रह्मणे नमः वेदगर्भाय नमः व्यासाय नमः वृन्दगणापते नमः महासारसुताय नमः विशाखदातेन्द्राय नमः अनीश्वराय नमः प्राणाय नमः प्राणायामराय नमः अमराय नमः विरुद्धहंते नमः यज्ञाय नमः प्रतिशामलाय नमः ब्रह्मण्याय नमः गौराय नमः गीताय नमः ब्रह्मण्याय नमः रामभ्याय नमः वंशोद्धिराय नमः वेदविद्याय नमः अक्षयभद्राय नमः वल्ली देवसेन समेत सुब्रह्मण्येश्वर स्वामी देवताभ्यो नमः नानाविध परिमलपत्रपुष्पाणि परिकल्पयामि पुष्पस्योपरि नित्योऽयं प्रदिशा धूमाघापयामि स्थापितदीपं दर्शयामि चतुर्थात्मने नमः पंचभूतात्मने नमः सप्तन्वर्तेन प्रशंसामि ओं प्राणाय स्वाहा उपानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणि महात्मां तत्त्वाय नैवेद्यं निवेदयामि मध्ये मध्ये उदकपाणिं समर्पयामि पूर्वापूर्वं समर्पयामि उत्तरावं समर्पयामि हस्तं प्रक्षालयामि मुखं प्रक्षालयामि पादौ प्रक्षालयामि करोवर्तनार्थे चन्द्रं समर्पयामि मङ्गलमहनीराजन आनंदनीराजनं परिकल्पयामि नीराजनान्तेन शुद्धात्मने सुमाय मंगलाय बलाय च गुरुशुक्रस्य राहवे केतवे नवमात्मानन्दो सानिधि एकदा ब्रह्मणो वार्ते गदेव यमानाय श्रीलोराजे नीराजनं परिकल्पयामि महावाय सपरिवारदेवताभ्यो नमः अन्नो आदित्य प्रचोदयात् आदित्याय नमः अधिष्ठानदेवताय स्वरूपाय हरस्त्राय नमः भारताय नमः एकादशसंताय हरिहराय नमः ब्रह्मणानन्दोषाय हरियोषगुणात्मस्वरूपाय नमः अननानन्दस्वरूपाय नमः एकादशस्वरूपाय नमः अद्वारान्यर्वशमशोपाशाय षोडशकलासिकाय हरिहराय नमः हरियानसप्तस्वरूपाय मोहिपुराय हरिहराय नमः अजटामजर्षान्वपाय ज्ञानकोटिब्रह्माण्डनायकाय तस्मासांशाय पूर्णक्षराम्बासमेत हरिहरपुत्राय प्रस्वामी नानाविध परिमलपत्रसौभाग्यकल्याणे परिकल्पयामि मल्लिकार्जुनदेवी परिणतामर्षान्सौभाग्यदेवताभ्यो नमः नानाविध परिमलपत्रपुष्पाणि परिकल्पयामि पुष्पस्योपरि धूपमाघ्रापयामि वनस्पतिर्भवेद्विद्वे नानागन्धे संविदो आग्रे सर्वदेवानां धूपोऽयं प्रतिविशदा धूपमाघ्रापयामि स्थापिता परिदीपं दर्शयामि परिदीपं जोयिंचु नीलार्घ्य प्रोक्ष
परिशिष्य प्रथमात्मने नमः द्वितीयात्मने नमः तृतीयात्मने नमः चतुर्थात्मने नमः पंचभूतात्मने नमः सप्तमतेन पञ्चां प्राणाय स्वाहा उपानाय स्वाहा ज्ञानाय स्वाहा दानाय स्वाहा समानाय स्वाहा ब्रह्मण्यो सानिधि एकदा ब्रह्मण उपदेव यजमान आष्टेय प्रसादि आनंद निराजन परिकल्पयामि निराजनान्त्रेण शुद्धा आचमनीं समर्पयामि नेत्रे सुरक्षां धारयामि नमस्कारान् समर्पयामि नमस्कारं करोमि परिणिता वड्यादिष्टान सोपान देवताभ्यो नमः आनंद नीराजनान्तरेण प्रार्थयामि हिरण्यपात्रं मधुरत्वमुनन्दरात्मनिसामीति एकदा ब्रह्मवाच्यदेव नमस्करोमि वेदात्मनाय विद्महे हिरण्यगर्भाधीमहि तन्नो ब्रह्म प्रचोदयात् अनयात श्रीमन्महाश्री हरिहरपुत्राय स्वामी देवता सुप्रियता सुप्रसन्ना वरदा भवतु पशोगुच्छमय्यमावदेवञ्च दिशोदशाः ज्योतिस्वरूपने शरणमे कल्पयामि देवलक्ष्मी देवताभ्यो नमः गन्धं परिकल्पयामि गन्धद्वारान्तरादर्शां कलशां करेमि ईश्वरे कुंधरो भूतानां स्वामी होपुपहिष्यं पारो प्रक्षालयां करोनाते चरणं भजामि आनंद नीराजनं परिकल्पयामि नीराजनानन्तरेण शुद्धाचुणी राजधीमहि तन्नो दीप प्रचोदयात् वन्दे सूर्यशिखाङ्कवर्णनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयञ्चपदं वन्दे शिवं शङ्करम् ॐ शान्ताकाराम्बुजगशयनं पद्मनाभं सुरेशम् अवकुण्डितो प्रसीद प्रसीद स्वामिन् जगन्नाथ यावत् पूजा वसानकं तावत्त्वं बिम्बेऽस्मिन् सन्निधिं कुरु प्राणप्रतिष्ठापनार्थे अक्षतां समर्पयामि महेराक्षरे ज्योतिषपुरमोदः दशवादनेनावशेरोमादः तस्मादङ्गमावभोजस्याय भोजने दानः श्रीमन्महा हरिहरपुत्राय प्रस्वादेवताभ्यो नमः गंगे गंगा गंगे योगोया योजानामिते उच्चते सर्वपापेभ्यो विष्णुलोकं स्वाहा सर्वश्री हरिहरपुत्राय स्वामिदेवता सुप्रियता सुप्रसन्ना वरदा भवतु दधिक्रावणो इति दधि ओम हिरण्यवाहवे सेनान्ये दिशाञ्च पदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः सस्मिञ्जराय द्विषे पदे पदेनां पदये नमो नमो बभ्रुषाय विव्याधने नानापदये नमो नमो हरिकेशाय उपवीरे पुष्कारां पदये नमो नमो भवस्येत्ये जगदापदये नमो नमो रुद्राय तदाविने क्षेत्राणां पदये नमो नमः सुराय पुण्डाय वनानां पदये नमो नमो रोहिताय स्तवते वृक्षाणां पदये नमो नमो मन्मे वाञ्जाय कक्षाणां पदये नमो नमो भुवन्ते वायुवसुरायोषधीनां पदये नमो नमो क्षेर्घोषाय कृतै देवतीनां पदये नमो नमो कृष्णवेदाय धावते सत्त्वनां पदये नमः नमस्सामानाय नित्याय नमो नमो वन्दते परिवन्दते सायूनां पदये नमो नमो निचेतवे परिजनारण्यानां पदये नमो नमः सुगाभ्यो जिगागुंभ्यो वृषणां पदये नमो नमः शिवभ्यो रत्नप्रबन्धानां पदये नमो नमो विष्णीशने गिरिधराय वृद्धानां पदये नमो नमो ईश्वभ्यो सर्वाणि पश्यपो नमो नमो आतन्वाने प्रपेदाने पश्यपो नमो नमो आयुष्यभ्यो विश्वभ्यो नमो नमो वंजदे परिवंजदे स्थायूनां पदये नमो नमो निचेरवे परिजनारण्यानां पदये नमो नमः सुगाभिभ्यो जिगागुंसभ्यो उष्णदां पदये नमो नमो सिमभ्यो रक्तं चरप्रकृन्तानां पदये नमो नमो विष्णीशने गिरिशराय कुलुञ्छानां पदये नमो नमो इषुमभ्यो धन्वानिभ्यश्चपो नमो नमो आतन्वानेभ्यः पैददानेभ्यश्चपो नमो नमो आयुष्यभ्यो विशुद्धभ्यश्चपो नमो नमो सभ्यो विद्यभ्यश्चपो नमो नमो आसीनेभ्यश्चयानेभ्यश्चपो नमो नमो सुभभ्यो जागृभ्यश्चपो नमो नमो तिष्ठभ्यो दावद्भ्यश्चपो नमो नमः सभाभ्यश्चपो नमो नमः नमाभ्याधिनेभ्यो विविध्यन्तेभ्यश्चपो नमो नमो गुणाभ्यश्रुकुम्मतेभ्यश्चपो नमो नमो जूसुला తర్వాత నృత్యేభ్యో ఉచ్చపదిభ్యశ్చపో నమో నమో వ్రాతేభ్యో వ్రాతపదిభ్యశ్చపో నమో నమో గణేభ్యో గణపతిభ్యశ్చపో నమో నమో ఒక్క పువ్వు పుష్పం పరికల్పయామి అనయా కృత ఆజ్యాభిషేక పూజనేన భగవాన్ సర్వాత్మకా సర్వం శ్రీ హరిహరపుత్రయ్యప్ప స్వామి దేవత सुप्रियता सुप्रसन्ना वरदा भवतु देवाय श्रीकंठाय त्रमक्कवर्तिने युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने नमो गिरिशाय शिवविष्टाय नमो मेढुष्टमाय च शुभदे नमो अश्वाय च वामनाय नमो बृहते च वर्षीयसे च नमो वृद्धाय संबुद्धने च नमो अग्र्याय च तदबाय नमः शवेशाजिराय च नमः शीघ्रियाय श्रीभ्याय नमो उर्म्याय च वस्वन्याय नमः सोदस्याय च दीप्याय च
नमो ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय च प्रजाय नमो मध्यमाय च प्रगल्भाय नमो जगन्याय बुद्ध्याय नमः श्रोभ्याय च वर्याय खल्याय नमः श्लोक्याय वसान्याय नमो वन्याय कक्षाय नमः श्रवाय च पतिश्रवाय नमः शेनाय च श्रुताय नमः शूराय च विन्दते च नमो वर्मिणे च वरोजने च नमो बिल्मिने च कवचने च नमः सुदाय च सुतसेनाय नमो दुन्दुभ्याय हन्याय नमो ऋषवे च प्रमुषाय नमो दूताय च प्रैताय च नमो निषङ्गिने च शुमते च नमः तीक्ष्णीषवे चाय जने च नमः स्वायुधाय सुन्वने च नमः सुज्जाय च बध्याय नमः काच्याय च नीप्याय नमः सूज्याय च सोमाय च गन्धं नमः सोमाय च रुद्राय च नमस्ताम्राय च कुङ्कुम ఒక పువ్వు నమస్కారాన్ సమర్పయామి అనయాగుత ఆద్య మధుస్నాన పూజనేన భగవాన్ సర్వాతగా హిరణ్యబాహవేశేనాన్యేర్షాండపదయే నమో నమో ఋక్షేభ్యో హరికేశేభ్య పశూనాపదయే నమో నమః सस्पिञ्जराय त्विषेमते पतेनां पदये नमो नमो बब्लुषाय विव्याजनेनानां पदये नमो नमो हरिकेशायोपवीजने पुष्टानां पदये नमो नमो भवस्येच्चै जगतां पदये नमो नमो रुद्रायार्ताविनेक्षेत्राणां पदये नमो नमः सूताय हंसाय वरानां पदये नमो नमो रोहिताय सपदे वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पदये नमो नमो हरि ओम नमो हिरण्यबाहु नमो भवाय च रुद्राय च नमः शर्वाय पशुपते च नमो नीलग्रीवाय श्रीकण्ठाय च नमः कवर्तिने च युक्तकेशाय च नमः सहस्राक्षाय च श्रीतन्मने च नमो गिरिशाय च शिवविष्टाय च नमो मीडुष्टमाय तेषुमते च नमो स्वमेघ्याय च विद्युज्याय च मीतियाय तप्याय नमो वाच्याय च रेश्म्याय नमो वास्तव्याय च वास्तुपाय च हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपते च नमो उग्राय च भीमाय नमो अग्रे वदाय दूरे वदाय नमो हंत्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय सुभद्राय च नमस्तित्याय च नमः शष्प्याय पेज्ञाय नमः निगत्याय च प्रभाष्याय च नमः हिरण्याय प्रपञ्चाय नमः क्यूंशिलाय च क्षेनाय च कवर्तिने च पुरस्तये च नमो गोष्ठ्याय कृष्याय नमः तल्प्याय च गेष्याय नमः काच्याय रणि काण्डसामि रणि तावत् तदन्तरण्डि अय्यप्पा नमो पग्रमाणाय च विघ्नते च नमः खेते च प्रखेते च नमो वक्किरिकेभ्यो देवानागुंह्रयेभ्यो नमो विच्छिन्नकेभ्यो नमो विच्छन्मन्तेभ्यो नमः आनिरहतेभ्यो नमामि भक्तेभ्यः द्रावे अन्नसस्पदे हिरण्यवर्णां हरिणीं सुवर्णरहितस्सजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तामवाहज्जातवेदो लक्ष्मीं मनपकामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषाणम् अस्य पूर्वां रथमध्यामस्तिनादप्रमोदिनीं श्रियं देवीमुपहये श्रीर्मा देवी प्रतिष्ठामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां वृणे आदित्यवर्णे तपसोऽभिजातो वनस्पतिस्थौ वृक्षोर्विद्वः तस्य फलान् दंशुमायान्तराय बाह्या लक्ष्मीमुपैतु मां देवसखकीर्तिश्च मणिनासः प्रादुर्भूतोऽस्विरां श्रेष्ठिं वाचस्तस्य महेमहि अशुनागं रूपमन्नस्य मयि श्रेष्ठेतामिषा कर्णमेन प्रजा भूता मयि सम्भवकर्णमा श्रियं वासे मे कुले मातरं पद्ममालिनीं आपस्विजन्ति कुले आर्षां पुष्करणीं पुष्टिपिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम्यकर्णीं निष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तामवाहज्जातवेदो लक्ष्मीं मनपकामिनीं यस्यां विश्वदस्यो मृष्ट्यं बबावादिस्य संगते दधिक्राव्नोकारशन्तिष्णोरस्य वाजिनः सरविनो मुखाग्रत प्रणायोगुं शिरोसे देवोपसवितोत्पुनः तच्चित्रेण पवित्रेण सूर्यसरस्वी मधुवातार्काशे मनुष्यदन्दवः मादीर्नस्तोषते मधुमक्तमुतौषते मधुमत्पार्थिवं व्रजा मृज्योनस्तु न पिता मधुमान्नो वनस्पतिर्मधुमागमस्तु सूर्यः मा दीर्घाभो बन्धुनः सारुप्रदिन्वायिन्मये सारिन्द्राय सामे पुरात्ने साधुर्मित्राय वरुणाय वावे बृहस्पते मधुभागं मदाभ्यः श्रीमन्महावाय तस्मन्मः हरिरपुत्राय स्वामी देवता संपूर्णानुग्रह प्रसाद सिद्धिद्वाराः मणिकण्ठस्वामी देवता संपूर्णानुग्रह प्रसाद सिद्ध्यर्थं हरिहरपुत्राय स्वामी देवता अनुग्रह प्रसाद सिद्ध्यर्थं इदानीं संप्रोक्षाः या फलिनीर्या फलापुष्पा जातपुष्पिणे बृहस्पति प्रसूतास्तानो चत्वगुम्मसः फलं मनोरथफलं पुत्रपौत्रप्रवर्धनमिस्मात् तस्मात् शिवं यस्य अतः शान्तिं प्रयश्च मे फलोदकेन स्नपयामि या फलिनीर्या फलापुष्पा जातपुष्पिणे बृहस्पति प्रसूतास्तानो चत्वगुम्मसः यदा पुष्पवान् प्रजावान् पशुमान् भवति चंद्रमा वापां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति
अग्निर्वा अपामायतनम् आयतनवान् भवति फलरस पुष्पाया च पुष्पिणे बृहस्पति फलं पुत्रपौत्रप्रवर्धनमस्मात् तस्मात् शिवं मे स्यात् शान्तिं प्रयच्छ मे फलोदकेन स्नपयामि फलं मनोर्धफलं पुत्रपौत्रप्रवर्धनमस्मात् तस्मात् शिवं मे स्यात् शान्तिं प्रयच्छ मे फलोदकेन स्नपयामि मणिकण्ठाय नमः फलं मनोदफलं पुत्रपौत्रप्रवर्धनमस्मात् तस्मात् शिवं मे स्यात् अतः शान्तिं प्रयच्छ मे या परिणीर्या फला पुष्पा या च पुष्पिणे बृहस्पति प्रसूतास्तानम् పంచామృతం గిన్నె చెంచనండి ఈ రక మనోర్ధఫలం పుత్రపౌత్రప్రవర్ధనమస్మాత్ తస్మాత్ శివం మే ఖాళీ గిన్నె యస్శాంతిం ప్రయశ్చ మే యా పరిణేర్యా ఫలా పుష్పాయా చ పుష్పిణే బృహస్పతి ప్రసూతాస్తానో మంచత్వగుణసః ఫలం మనోర్ధఫలం పుత్రపౌత్రప్రవర్ధనమస్మాత్ తస్మాత్ శివం మే స్యాత్ అతః శాంతిం ప్రయశ్చ మే या परिणेर्या अतः शान्तिं प्रयश्च मे भोगे फलश्च खर्जूरै नागवल्लीदलैर्युक्तं मुक्ताचूर्ण समायुक्तं ताम्बूलं प्रतिगृह्यतां हिरण्यगर्भगर्भस्थं येम बीजं विभावसो अनन्तपुण्यफलदम् अतः शान्तिं प्रयश्च मे आवाहित मणिकण्ठाय नमः फलाभिषेकं परिकल्पयामि फलं मनोर्धफलं पुत्रपौत्रप्रवर्धनं यस्मात् तस्मात् शिवं मे स्यात् शान्तिं प्रयश्च मे फलोदकेन स्नपयामि या परिणीर्या फला पुष्पाया च पुष्पिणे बृहस्पति प्रसूतास्तारो मंशत्वगुणसः फलं मनोर्धफलं पुत्रपौत्रप्रवर्धनं तस्मात् शिवं मे स्यात् शान्तिं प्रयश्च मे फलोदकेन स्नपयामि मणिकण्ठाय नमः फलं मनोर्धफलं पुत्रपौत्रप्रवर्धनमस्मात् तस्मात् शिवं मे स्यात् शान्तिं प्रयश्च मे फलोदकेन स्नपयामि फल उदकस्नानान्तरेण मणिकण्ठाय नमः योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वापां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति ॐ या परिरो फलोदकेन स्नपयामि फलं मनोर्धफलं पुत्रपौत्रप्रवर्धनं यस्मात् तस्मात् शिवं मे स्यात् शान्तिं प्रयश्च मे फलोदकेन स्नपयामि हिरण्यगर्भगर्भस्थं येम बीजं विभावसो अनन्तपुण्यफलदम् अतः शान्तिं प्रयश्च मे आवाहित सपरिवारदेवताभ्यो नमः योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वापां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति फलोदकेन स्नपयामि मणिकण्ठाय नमः फलं मनोर्धफलं पुत्रपौत्रप्रवर्धनमस्मात् मे स्यात् शान्तिं प्रयश्च मे फलोदकेन स्नपयामि हिरण्यगर्भगर्भस्थं येम बीजं विभावसो प्रयश्च मे सम्राजं च विराजं च विश्रीर्याचने गृहे लक्ष्मीराशस्यामुखे दयामा परिपादयामानो गुंसे जातवेदो गामश्वं पुरुषं जगतो अभिभ्रगग्नाभिः श्रियामा परिपादया आवाहित श्रीमन्महाः मणिकण्ठस्वामिदेवताभ्यो नमः रसाभिषेकं परिकल्पयामि मधुवातास्ताय च मनुष्यन्ति सिन्धवः माधीर्नः सन्तोषते मधुमक्तमुदौषते मधुमत्पात्तिकुं व्रजा मरुज्जो नस्तु नः पिताः मधुमान्नो वनस्पतिर्मधुमागम् अस्तु सूर्यः मा दीर्घावो भवन्तु नः नो मुञ्चत्वगुम्मसः
फलं मनोर्धफलं पुत्रपौत्रप्रवर्धनमिस्मात् तस्मात् शिवं मे स्यात् अतः शान्तिं प्रयश्च मे फलोदकेन स्नपयामि हरिहरपुत्रायप्प स्वामिदेवताभ्यो नमः फल उदकस्नानान्तरेण पुनरपि शुद्धोदकेन स्नपयामि संकल्प फलोदकेन स्नपयामि श्रीमन्महामणिकण्ठाय नमः फलोदकस्नानान्तरेण पुनरपि शुद्धोदकेन स्नपयामि आपो इष्टामयोपवहस्तारभूच्छेददातन महेरणादिक्षते योपशिवदमोरसादस्यवादेनावस्तेरुमादरादस्मादरङ्गमावो यस्य क्षयायिन्वदः भोजनयथा जनाः कराखण्डखाद्येषु ददक्षीरक्षतानि च आहारं भक्षभोज्यं च नैवेद्यं प्रतिगृह्यतां आवायतस्त्रीमन्महाः मणिकण्ठस्वामिदेवताभ्यो नमः नानाविध शर्करं प्रपौत्रप्रवर्धनमिस्मात् तस्मात् शिवं मे स्यात् अतः शान्तिं प्रयश्च मे पुनरपि शुद्धोदकेन स्नपयामि शुद्धोदकेन स्नपय चुक्कनीलु वयु गन्धं परिकल्पयामि गन्धं बुट्टुबेट्टु कुंकुम बुट्टुबेट्टु परिमलद्रव्याणि समर्पयामि ఒక పువ్వు పెట్టు पुष्पै पूजयामि अनया कृता पंचफलाभिषेक पूजनेन भगवान् सर्वाधिकारं श्री हरिहरपुत्रायप्प स्वामी देवता सुप्रियता सुप्रसन्ना वरदा भवतु मणिकण्ठ निर्माल्यं विसृजेत् श्रेष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महायातो श्रीमन्महामणिकण्ठस्वामिदेवताभ्यो नमः भस्मोदकेन स्नपयामि पुनरपि शुद्धोदकं निक्षिप्य एकपूजनेन भगवान् सर्वाधिकारं श्री हरिहरपुत्रायप्प स्वामिदेवता सुप्रियता सुप्रसन्ना वरदा भवतु पुनरपि शुद्धोदकं निक्षिप्य गन्धं परिकल्पयामि कुङ्कुमविलेपनं परिकल्पयामि परिमलद्रव्याणि परिकल्पयामि पूजार्थे ऋतुकालोद्भव सौभाग्यद्रव्याणि परिकल्पयामि पुष्पैः पूजय नमस्करोमि अनया कृता श्रीमन्महाः महा आवाहन सपरिवार देवता संपूर्ण प्रसार सिद्धि द्वारा इष्टकाम्यार्थफलसिद्धिरस्ति भवन्तो महन्तो न गृह्णन्निजं कुङ्कुमं काञ्चना दिव्यं कामना कामसम्भवा कुङ्कुमेनार्चिता देवगृहाण श्रीमन्मः मणिकण्ठाय नमः कुङ्कुमोदकेन स्नपयामि हरिद्रं काञ्चना दिव्यं कामना कामसम्भवा हरिद्रेणार्चिता देवगृहाण मणिकण्ठाय नमः कुङ्कुमोदकेन स्नपयामि मणिकण्ठस्वामिदेवता सम्पूर्णानुग्रहप्रसादसिद्ध्यर्थं श्रीमन्महाः यजमानस्याः समस्तसन्मङ्गलावाप्तिद्वारा अखण्डित सौभाग्य योग्यताफलसिद्धिद्वारा परमेश्वरानुग्रहप्रसादसिद्धिरस्ति भवन्तो महन्तो न गृह्णन्तो तथास्तु कुङ्कुमोदकेन स्नपयामि कुङ्कुमोदकस्नानान्तरेण मणिकण्ठाय नमः पुनरपि शुद्धोदकेन स्नपयामि पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवते चन्द्रमा वापां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवते पुष्प उदकेन स्नपयामि पूजनेन भगवान् सर्वात्मका सर्वं श्री हरिहरपुत्रायप्प स्वामिदेवता सुप्रियता सुप्रसन्ना वरदा भवतु फलोदकं निक्षिप्य शुद्धोदकेन स्नपयामि गन्धं परिकल्पयामि कुङ्कुमविलेपनं परिकल्पयामि परिमलद्रव्याणि परिकल्पयामि पुष्पं परिकल्पयामि अनयाग्रपुष्पाभिषेकपूजनेन भगवान् सर्वाधिकारं श्री हरिहरपुत्रायप्प स्वामिदेवता सुप्रियता सुप्रसन्ना वरदा
ओम महावेदने नमः मार्ताय नमः जगदीश्वराय नमः लोकाध्यक्षाय नमः गण्ये नमः देवदे नमः प्रमेयप्राक्रमाय नमः ब्रह्मारूढाय नमः ओम गजारूढाय नमः मायारूढाय नमः महेश्वराय नमः नानाराजराय नमः आनन्दाय नमः नानाद्याव्याजाय नमः नानारूपधाय नमः देवीराय नमः ओम नानाप्राणेभ्याय नमः भोगेशाय नमः बुद्धाय नमः विद्याय नमः ओम महारूपाय नमः महाप्रभवे नमः मायादेवताय नमः मान्याय नमः महावीराय नमः महागुणाय नमः महाजैवाय नमः महारुद्राय नमः वेशाय नमः ओम विशुभोदकाय नमः विघ्नेशाय नमः वीरभद्रेशाय नमः भैरवाय नमः गणपतिवाय नमः मेरुसंघसमाधीनाय नमः वृषंगदेवाय नमः देवाय नमः ओम भद्राय नमः जगन्नाथाय नमः गणनाथाय नमः गणेश्वराय नमः महायोगिने नमः पराक्रमाय नमः नागाय नमः नागेशाय नमः विजयाक्षाय नमः विभूताय नमः योगेशाय नमः ओम सनातनाय नमः सुगुणाय नमः निर्गुणाय नमः नित्याय नमः नित्यपुत्राय नमः निराशयाय नमः लोकाशयाय नमः गणाधीशाय नमः ओम निदर्शनगणाधिकाय नमः समारूपाय नमः मृगाधवन्याय नमः विमूर्ते नमः दैत्यमधनाय नमः ओम महाश्रेष्ठाय नमः दिव्यालंकार संयुक्ताय नमः महागवलाय नमः प्रत्यय नमः प्रभोत्तमाय नमः कालज्ञाने नमः महाज्ञाने नमः कामलाय नमः गौलेक्षाय नमः गरुड़ाय नमः महावृक्षाय नमः नन्दावित्रे नमः विभववेंकटाय नमः रोज्ञाय नमः रोगन्धे नमः बालाय नमः वरदाम्बा समेत हरिहरपुत्राय स्वामी देवताभ्यो नमः नानाविध परिमलपत्र पुष्पाणि परिकल्पयामि मल्लिकार्जुनन्दने मारिचालने भवमयामि पूजाकम् पुष्पाणि प्रतिष्ठतां पुष्पं परिकल्पयामि पुष्पस्योपरि धूपं परिवार देव यजमान आयुष्योल्लासी आनंद नीराजन परिकल्पयामि नीराजनानंतरेण शुद्ध आचमनीयं समर्पयामि नेत्रेषु
మంగళం శంకరాయ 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 మంగళం శంకరీ మనోహరాయ శంకరాయ మంగళం ఆనంద నీరాజనం పరికల్పయామి నీరా కర్పూరం బిళ్ళలు వేసుకోదంట కావాలి ఇక్కడ నుంచి మొత్తం అక్కడ చూపించి గణపతి సుబ్రహ్మణ్యం అయ్యప్ప దాకా చూపించి ఓం అతమంత్ర పుష్పం ఓం యజ్ఞేన యజ్ఞమైనంత దేవాస్థాని ధర్మాని ప్రథమామ్యాసనో దేహనాగం మహిమానశ్చ చంద్రేత్ర పూర్వే సాధ్యా సంతి దేవాః ఓం రాజాది రాజాయ ప్రసన్న సాహినే నమో వయం వై శ్రవణాయ కుర్మహే సమే కామాయ మశ్యం కామేశ్వరో వై శ్రవణో తరపేషష్టో గోపిగీతో మర్త పరివేష్టారో మర్తస్యావ సంగ్రహే ఆదిశివస్య కామప్రే యజ్ఞో వై విష్ణుః యజ్ఞ ఏవాంతర ప్రతిష్టతే తోదోతే విష్ణవే స్వాహా యజ్ఞాయ స్వాహా ప్రతిష్ఠాయ స్వాయేతి నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణు ప్రచోదయాత్ మహాదేవ్యై చ విద్మహే రామి లోకవీరం లోకవీరం మహాపూజ్యం సర్వరక్షాకరం విభుం పార్వతీ హృదయానందం శాస్త్రారం ప్రణామం సర్వవిఘ్నోహరం దేవం శాస్త్రారం ప్రణామి స్వామి శరణమయ్యప్ప అస్మత్కులేశ్వరం దేవం అశ్వశత్రు వినాశనం అస్మచితా ప్రదాతారం శాస్త్రారం ప్రణామి స్వామి శరణమయ్యప్ప ప్రణామి స్వామి శరణమయ్యప్ప మజరతస్య మేరసో నిత్యం ఉత్తమవేన తస్య ప్రసన్నో భగవాన్ శాస్త్రావసిమాసి స్వామి శరణమయ్యప్ప ఓం శ్రీ భూతనాథ సదానంద సర్వభూతాదయాపర రక్ష రక్ష మహాబాహో శాస్త్రే తుభ్యం నమో నమః స్వామి దయాపర రక్ష రక్ష మహాబాహో శాస్త్రే తుభ్యం నమో నమః స్వామి తుభ్యం నమో నమః స్వామి శబరి పర్వతే పూజ్యం శాంతమానసం శరణాగరవత్సల అన్యదా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భావేన రక్ష రక్ష శబరిగిరీశ నమస్కారాన్ సమర్పయామి ఛత్రమాచ్ఛాదయామి చామరాభ్యామి ధ్యామి నృత్యం దర్శయామి గీతం శ్రావయామి అశ్వానారోయామి